अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव। शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश। ब्रह्मेङ्गितात्ते जगतिं विधत्ते तद्रक्षणं चैव हरिस्थताहं। संहारकारी चराचरस्य विभागकृत्यं हि गुणत्रयस्य। तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्यै। त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः। अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान। यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष। त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च। वेदाविकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि। त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः। त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः। अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः। अनन्तविज्ञानघनो ह्यनेक ब्रह्माण्डहेतुः परमप्रकाशः। तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश। मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः। गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम्। इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमाम्। विना प्रसादं ते न स्यात् काशीवासः कदाचन। दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत्। तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा। माघमासी चतुर्थ्यां यो भौमवारे विदूदये। अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत्। संहृत्य तस्य सङ्कष्टं स्तोत्रपाठेन यो नुयात्। तस्यापि सकलान् कामान् यच्छ लक्ष्मीमनेकधा। य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च। अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह। अतो ढुण्ढिरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि। ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं। स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति। इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री गोपाल अष्टोत्तरशतनाम स्तोत्रम्। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं। नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम्। सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली। गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः। ॐ अस्य श्री गोपालशतनामस्तोत्रस्य नारद ऋषिः अनुष्टुप् छन्दः। श्रीगोपालः परमात्मा देवता। श्रीगोपालप्रीत्यर्थे शतनामपाठे विनियोगः। गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः। गम्भीरो गगनो गोपी प्राणभृत्प्राणधारकः। पतितानन्दनो नन्दी नन्दीशः कंससूदनः। नारायणो नरत्राता नरकार्णवतारकः। नवनीतप्रियो नेता नवीनघनसुन्दरः। नवबालकवात्सल्यो ललितानन्दतत्परः। पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः। करुणः करुणानाथः कैवल्यसुखदायकः। कदम्बकुसुमावेशी कदम्बवनमन्दिरः। कादम्बी विमदामोघ कुर्णलोचनपङ्कजः। कामी कान्तकलानन्दी कान्तः कामनिधिः कविः। कौमोदकी गदापाणिः कवीन्द्रो गतिमान्हरः। कसलेशः कलानाथः कैवल्यः सुखसागरः। केशवः केशिहा केशः
कलिकल्मषनाशनः कृपालुः करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदं प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद्विश्वत् प्राणदो विश्ववन्दितः विश्वेशः समनस्त्राता विश्वेश्वरः सुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखप्रदो दाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रसिदो रासी रासानन्दकरो रसः राधिकाराधितो राधा प्राणेशः प्रेमसागरः नाम्नां शतं समासेन तव स्नेहात् प्रकाशितम् अप्रकाश्यमिमं मन्त्रं गोपनीयं प्रयत्नतः यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत् पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत् पठनाद्देव देवेशी भोगमुक्तफलं लभेत् सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत् जपलक्षेण सिद्धं स्यात् सत्यं सत्यं न संशयः किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। जय जय श्री हरगौरी संवादे श्री गोपाल शतनाम स्तोत्रम्। ओम तत्सत् श्री गोपालार्पणमस्तु। अथ श्री राधाष्टकम्। कृष्णाराध्यं जगत्सेव्यां जगद्गुरु जगत्प्रसूं नमामि मातरं राधां कृष्णाराधन तत्पराम् कृष्णसुखप्रदात्रीं च कृष्णप्राणप्रियां शुभां राधां कृष्णमयीं दिव्यां कृष्णहृदिस्थितां भजे गोविन्दानन्दिनीं राधां गोविन्दमोहिनीं परां गोविन्दरदवन्दे सर्वकान्तशिरोमणिं शरणागतसम्भर्त्री मार्तत्राणपरायणां ज्ञानभक्तिप्रदां देवीं राधां वन्दे जगद्गुरुं प्रेमस्वरूपिणीं श्यामां महाभावमयीं परां ज्ञानमयीं जगद्धात्रीं भजामि राधिकां सदा व्रजेश्वरीं सखो सेव्यां वृन्दावनविहारिणीं देवीं वृन्दावनेश्वरीं प्रपद्येऽहं सदा नतः सर्वसूरनरैर्गीतां महादेवीं हरिं प्रियां कृष्णानुरूपसौगिण्यां श्रीराधिकामहं भजे मातर्नमामि राधे त्वां करुणापूरितान्तरां प्रेमभक्तिप्रदानेन प्रपन्नं पाहि मां सदा। श्रीराधाष्टकम्। ओम तत्सत् श्री राधार्पणमस्तु।